ನಿಮ್ಮದೇ ಆದ ನಾಗವೇ ಮಹಾಮಾಯಾ ಚಾನಲಿಗೆ ನಿಮಗೆ ಸ್ವಾಗತ. ಶ್ರಾವಣ ಮಾಸದ ಶುಕ್ಲಪಕ್ಷದ ಏಕಾದಶಿ ತಿಥಿಯಂದು ಬರುವ ಏಕಾದಶಿಯನ್ನು ಶ್ರಾವಣಪುತ್ರದ ಏಕಾದಶಿ ಅಥವಾ ಪವಿತ್ರೋಪನ ಏಕಾದಶಿ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ. ಪವಿತ್ರ ಏಕಾದಶಿ ಅನ್ನುವುದು ಈ ಏಕಾದಶಿಯ ಇನ್ನೊಂದು ಹೆಸರು. ಈ ಶುಭ ಏಕಾದಶಿಯ ದಿನ ಪ್ರೀತಿಯೋಗವು ಬಂದಿದೆ. ಈ ದಿನ ನಾವು ಶೌನಕ ಮುನಿಗಳು ಹೇಳಿರುವ ಪಾಂಡುರಂಗ ವಿಠ್ಠಲ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಇಂದು ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧೆ ಹಾಗೂ ಭಕ್ತಿಯಿಂದ 108 ಬಾರಿ ಕೇಳಿದರೆ ಇಡೀ ಶ್ರಾವಣ ಮಾಸದ ಫಲ ಒಂದೇ ದಿನದಲ್ಲಿ ಸಿಗುತ್ತದೆ. ಮನಸ್ಸಿನ ಶಾಂತಿಯನ್ನು ಕಾಪಾಡಿಕೊಳ್ಳಲು ಈ ಮಂತ್ರವು ಸಹಾಯ ಮಾಡುತ್ತದೆ. ಉತ್ತಮ ಆರೋಗ್ಯ ಭಾಗ್ಯವು ಲಭಿಸುತ್ತದೆ. ಸಂಕಟಗಳು ನಾಶವಾಗುತ್ತವೆ. ಆಧ್ಯಾತ್ಮಿಕ ದಿವ್ಯ ಅನುಭವವಾಗುತ್ತದೆ. ರಕ್ಷಣೆಯು ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಈ ಭೂಮಿಯನ್ನು ತ್ಯಜಿಸಿದ ನಂತರ ಮೋಕ್ಷ ಪ್ರಾಪ್ತಿಯು ಆಗುತ್ತದೆ. ಇವತ್ತು ಏಕಾದಶಿಯಾಗಿರುವುದರಿಂದ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವಾಗ ಕೈಗಳಲ್ಲಿ ಈ ಮುದ್ರೆಯನ್ನು ಹಿಡಿದುಕೊಳ್ಳಿ. ಈ ಮುದ್ರೆಯ ಹೆಸರು ವಿಷ್ಣು ಮುದ್ರೆ. ನೀವು ಚಾನಲಿಗೆ ಮೊದಲನೇ ಬಾರಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನನ್ನು ಒತ್ತಿ. ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಹೈಪ್ ಮಾಡುವುದನ್ನು ಮರೆಯಬೇಡಿ ಮತ್ತು ಹರೇ ವಾಸುದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಕ್ಲೀಂ ವಿಠಲಃ ಪಾಂಡುರಂಗೇಶ ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः क्लीं विठ्ठलः पाण्डुरङ्गेश। ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित्। शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः। क्लीं विठ्ठलः पाण्डुरङ्गेश ईशः श्रीशो विशेषजित् शेषशायी शम्भुवन्द्यः शरण्यः शङ्करप्रियः।